गुरुत्वं विस्तारं क्षितिधरपतिः पार्वतीनिजात् नितम्बादात्तिच्या त्वयि हरणरूपेण निदधे। अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बः प्राग्भारास्पगयति लघुत्वं नयति च। करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामोरुभ्या उभयमपि निर्जित्य भवति। सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विदिग्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि। पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गे ते विषमविशिखो बाढमकृत। यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मानाः स्फुरमकुटशानैकनिशिताः। श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ। ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षालक्ष्मीररुणहरिचूडामणिरुचिः। नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते। असूयत्यत्तन्तं यदभिहननाय सृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे।